रुद्रायां शुभजितो श्रीमान् श्रीमद्गोत्रपवस्यां बाणवालगोत्रपवस्यां दन्ति माधुरीनामदेस्यां धर्मपत्नीं शालिनीरिधिनामदेस्याम् एतद् दम्पत्यो पुत्रस्य नामदेस्याम् अभियुक्तरेड्डिनामदेस्याम् अनन्यरेड्डिनामदेस्याम् यजमानस्यां मातुः कान्तमनामदेस्याम् यजमानस्यां सहकुटुम्बस्यां सबान्धवस्यां सकल अभिद्यर्थवृत्रदेवता प्रीत्यर्थवृत्रदेवता अर्चन अभिषेक पूजा करिष्यामाणः दन्ति मातुरीनामदेस्यां धर्मपत्नीं शालिनीरिधिनामदेस्याम् एतद् दम्पत्योः विवाह वार्षिकोत्सव सन्दर्भेण रुद्रदेवता प्रीत्यर्थम् अस्मिन् आलये प्रतिष्ठाः सर्वदेवता अनुसिद्ध्यर्थम् अभिषेकमाचरिष्यामाणः। ओम नमो भगवते रुद्राय नमः शिवाय। नमस्ते रुद्रमन्यवुतो दशमे नमः। नमस्ते अस्तु धन्वने बाहुभ्यामुदते नमः। यात शिवतमा शिवं भवूपते दनुः शिवा शरव्याया तपतया नो रुद्रमुडया